शापेनास्तङ्गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छायातर्षु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचितबला विप्रयुक्तः सकामी नीत्वामाशान् कनकवलयाभ्रंशरिक्तः प्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्ट शानु वप्रक्रीडा परिणत गज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथामपि पुरः कौतुकाधानो हेतः अन्तर्बाष्पश्चिरमनुचर राजराजस्य दधौ मेघालोके भवति सुखिनः पन्नोत्थावृत्ति चेतः कण्ठश्लेष प्रणयिनि जने किं पुनर्दूर संस्थे प्रत्याशन्ने नभसि द्वैता जीविता लम्बनार्थी जीमूतेन सकुशलमयीं हरिष्यन् प्रवृत्तिं सप्रत्याग्रये कुटजकुसुमयि कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुखवचनं स्वागतं व्यजहार धूमज्योति सलिलमरुतां संनिपातः कमेघ सन्देशार्था कपटुकरुण्यै प्राणिभिः प्रापणी